विश्वरूपाः वजवो वदन्ति सारो मन्त्रीशमूर्जं दुहानादे दुर्वागस्मानुदुस्तुदैतो अयं मुहूर्तस्सुमुहूर्तोऽस्तु एतत्सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां ये ये ग्रहाः अत्यन्तमकूल्यतः फलसिद्धिरस्तु श्रीधमत्तमानन्दागन्धरं सुरसेवितं अजेयं लोककर्तारं विश्वकर्माणमव्ययम् रागादिन्दुवोत्पन्नः सारगात्या महर्षयः पञ्चवेदप्रवर्ताः समर्थयास्ते निरन्तरम् तद्यो जातायुवतेभ्यो पञ्चभ्यो जयदिक्तरे मन्वादिभ्यो नो पञ्चब्रह्मस्तेभ्यान्महम् पञ्चब्रह्मस्वरूपायादित्यादिकारकाः ब्रह्म विष्णु महेशेन्द्र सूर्यमूर्तेश्वराभ्यहम् 50 कोटि विस्तीर्ण भूमंडल निवासिनः तेभ्यो ब्रह्मग्रेणेभ्यो ब्राह्मणेभ्यो नमो नमः सकल भुवन वीजंबादि स्वरूपम् निगोमितमाद्यंकारणं ब्रह्ममूर्तेः प्रणामे विचिन्त्यं प्राणिरावृण्यवासं प्रकृतिमनभानं जुततत्त्वं भजामि यतो यस्सम्पदमितते योद्दिं विद्यां प्रतिभाञ्जरायो सिद्धान्त वेदावृजिम्बलञ्च अजावधीरत्पदमाश्रयामि श्रीमदादित्यमन ब्रह्मस्वरूपाभ्यो उमामहेश्वराभ्यो नमः श्रीपराशक्तिमेधस्वरूपाभ्यो लक्ष्मीनारायणाभ्यो नमः श्री इच्छाशक्तित्वस्तु ब्रह्मस्वरूपाभ्यो वारेन्द्रभ्यो नमः श्री क्रियाशक्ति शिल्पी ब्रह्मस्वरूपाभ्यो अजयवृन्द्राभ्यो नमः श्री ज्ञानशक्ति विश्वज्ञ ब्रह्मस्वरूपाभ्यो भास्कराभ्यो नमः।